कृष्णचौराष्टकम्। व्रजे प्रसिद्धं नवनीतचौरं गोपाङ्गनानां च दुकूलचौरम् अनेकजन्मार्जित पापचौरं चौराग्रगण्यं पुरुषं नमामि। श्रीराधिकाय हृदयस्य चौरं नवमुदश्यामलकान्तिचौरं पदाश्रितानां च समस्तचौरं चौराग्रगण्यं पुरुषं नमामि। अकिञ्चनीकृत्य पदाश्रितं या करोति भिक्षुं पदिगेहहीनं केनाप्यहो भीषणचौरयेदृक् दृष्टिश्रितवान् जगत्त्रयेऽपि। यदीयनामापि हरत्यशेषं गिरिप्रसारान् अपि पापराशिन् आचार्यरूपो ननो चौरयेदृक् दृष्टश्रुतवान् मया कदापि। धनं च मानं च तदिन्द्रियाणि प्राणां च हृत्वा मम सर्वमेव फलायसे कुत्र धोत्रोऽध्य चौर्यं त्वं भक्तिधाम्नासि मया निरुद्धा। सीनसि घोरं यमपाशबन्धं विनसि भीमं भवपाशबन्धं सीनसि सर्वस्य समस्तबन्धं नैवात्मनो भक्त कृतं तु बन्धम्। मन्मानसे तामसराशि घोरे कारागृहे दुःखमये निबद्धं लभस्व हि चौरहरे चिराय शौचर्यदोषो चितमेव दण्डम्। कारागृहे वस सदा हृदये मदीये मद्भक्तिपाशदृढबन्धना निश्चलासन् त्वां कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्य चौरहृदयान् न हि मोचयामि।